पश्चात् किं बाहो किमोरुपादावोच्यते ब्रह्मणोऽस्य मुखमासीन् बाहो राजन्यः कृतः भूगतस्य मदभ्यां शुद्रोऽजायता चन्द्रमा मनसो जाता चक्षुः शुद्रोऽजायता श्रोतान्दाविषप्राणात्मुखादग्नि रजायतः नाभ्यायासीदन्तरिक्षभं शिरश्चौद्यौ समवर्तत पदभ्यं भूमिर्दिशः श्रोत्रं दधा लोकान् यकल्पयन्नाजत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तोषाशिराज्यः ग्रीष्मवा वेद्मः शरद्भवेः शताशान्तरिधस्त्रिया सप्तमशिधस्कृताः देवा यज्ञमतन्मना नरन्नपुरुखं पशुं जगेन यज्ञमेजन्त देवास्तानि धर्मान् प्रथमान्यासन्नातेहनाकं महिमानः सचन्त यत्र पुरवेदाभ्याः सन्ति देवा नरभ्यः सम्पृतभेदशाच्चविष्टकर्मणा समवर्तताग्रे पुस्तकस्थापितब्रह्मवेदितान्वतस्य देवा मा जानमग्रे वेदाहमेतत्पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव वेदे स्वाहा मृतमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनि